श्वेतांबरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणी सहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुमुहुरमुहुः। अथ चन्द्रकवचं श्रीगणेशाय नमः। ॐ अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशी पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरो तारापतिः पातु मृगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विदु सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्दिकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेतांबरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणी सहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुमुहुरमुहुः। अथ चन्द्रकवचं श्रीगणेशाय नमः। ॐ अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशी पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः
कटिं पातु सुधाकरः पूरो तारापतिः पातु मृगांको जानुनि सदा अब्दिजः पातु मे जंघे पातु पादौ विदु सदा सर्वाण्यन्यानि चांगानि पातु चंदोखिलं वपुः एतद्दिकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेतांबरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणी सहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दु मुहुरमुहुः। अथ चन्द्रकवचं श्रीगणेशाय नमः। ॐ अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशी पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः पूरो तारापतिः पातु मृगांको जानुनि सदा अब्दिजः पातु मे जंघे पातु पादौ विदु सदा सर्वाण्यन्यानि चांगानि पातु चन्दोखिलं वपुः एतद्दिकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेतांबरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणी सहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणी प्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दु मुहुरमुहुः। अथ चन्द्रकवचं श्रीगणेशाय नमः। ॐ अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशी पातु शिरोदेशं भालं पातु कलानिधिः
चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरो तारापतिः पातु मृगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विदु सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्दिकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुमुहुरमुहुः। अथ चन्द्रकवचं श्रीगणेशाय नमः। ॐ अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशी पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरो तारापतिः पातु मृगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विदु सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्दिकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुमुहुरमुहुः। अथ चन्द्रकवचं श्रीगणेशाय नमः। ॐ अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः
अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरो तारापतिः पातु मृगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विदु सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धिकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेताम्बरः श्वेतवपुः किरीटे श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुमुहुरमुहुः। अथ चन्द्रकवचं श्रीगणेशाय नमः। ॐ अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरो तारापतिः पातु मृगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विदु सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धिकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेताम्बरः श्वेतवपुः किरीटे श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः
पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुमुहुर्मुहुः। अथ चन्द्रकवचं श्रीगणेशाय नमः। ॐ अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः। श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं। शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरो तारापतिः पातु मृगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विदु सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धिकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुमुहुर्मुहुः। अथ चन्द्रकवचं श्रीगणेशाय नमः। ॐ अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः। श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं। शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरो तारापतिः पातु मृगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विदु सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धिकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः
श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुमुहुरमुहुः। अथ चन्द्रकवचं श्रीगणेशाय नमः। ॐ अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशी पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरो तारापतिः पातु मृगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विदु सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धिकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुमुहुरमुहुः। अथ चन्द्रकवचं श्रीगणेशाय नमः। ॐ अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशी पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरो तारापतिः पातु मृगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे
पातु पादौ विदु सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धिकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुमुहुरमुहुः। अथ चन्द्रकवचं श्रीगणेशाय नमः। ॐ अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशी पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरो तारापतिः पातु मृगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विदु सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्धिकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुमुहुरमुहुः। अथ चन्द्रकवचं श्रीगणेशाय नमः। ॐ अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशी पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः
पातु कंठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरो तारापतिः पातु मृगाङ्को जानुनि सदा अब्दिजः पातु मे जङ्घे पातु पादौ विदु सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्दिकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रो मृतात्मा वरदः शुशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः बालचन्द्र नमोऽस्तु ते सुधामया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुमुहुरमुहुः। अथ चन्द्रकवचं श्रीगणेशाय नमः। ॐ अस्य श्रीचन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशी पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं शपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरो तारापतिः पातु मृगाङ्को जानुनि सदा अब्दिजः पातु मे जङ्घे पातु पादौ विदु सदा सर्वाण्यन्यानि चाङ्गानि पातु चन्दोऽखिलं वपुः एतद्दिकवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्।